अथ चतुर्थं दशकम् अष्टाङ्गयोगवर्णनम् योगसिद्धिवर्णनम् च कल्यता मम कुरुष्व तावतीं कल्यते भवदुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टया श्रवतु तुष्टिमाप्नुयाम् ब्रह्मचर्य दृढतादिभिर्यमैराप्लवादि नियमैश्च भाविताः कुर्महे दृढममी सुखासनम् पङ्कजात्यमवि वा भवत्पराः तारमन्तरणचिन्त्य सन्ततम् प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषया ददा बहृत् यास्मके भवतुपासनोन्मुखाः अस्फुटे वपुषि ते प्रयत्नतः धारये मुहुर्मुहुः तेन भक्तिरसमन्तरात्रता उत्वकेम भवदङ्कृचिन्तकाः विस्फुटावयवेत्तसुन्दरम् त्वत्त्वबुश्चुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोग निरता त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीन् उन्मिषन् मधुरता हृदात्मनां सान्द्रमोदरसरूपमान्तरम् ब्रह्मरूपमयि देव भासते तत्समावतरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरपे महि च धारणाधिकम् इत्थमप्यसन निर्भरोलसत्त्वत्परात्मक सुख कल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेक शुकनारदादिवत् त्वत्समाधिविजयेतु यः पुनर्मङ्क्षुमोक्षरसिक्क्रमेण वा योगवश्यमनिलं शताश्रयै नयत्यज शुनं नयाशनैः लिङ्गतेऽहमपि सन्त्यजन्नतः लीयते त्वयि परे निराग्रहः भूत्वलोककुतुकीर्तुमु ततः सार्थमेव करणैर्निरीयते अग्निवासरवलक्षभक्षकैरुद्धरायण जुषा च दैवतैः प्रापितो रविपतं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्थितोत्तमहरालये यथा शेषवक्त्रधनोस्मनात्यते दीयते भवतु पार्श्वयस्तथा वेदसः पदमदः पुरैव वा तत्र वा तव पते तवा वसन् प्राकृतः प्रलययेति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते सव्विभित्य जगतण्डमोजसा तस्य च क्षितिपयोमहो निलत् प्रकृति सप्तकावृतिः तत्ततात्मकतया विशंसुकी याति ते पदममावृतं विपो अर्चिरादिगतिमीदृशौ विरचन् विच्युतिर्नपत्यते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम् नारायणाखिल कुरो भगवन्नमस्ते नारायणाखिल कुरो भगवन्नमस्ते अथ पञ्चमं दशकम् विराट् पुरुषोत्पत्तिवर्णनम् व्यक्ता व्यक्तमिदं न किञ्चिदभवत् प्राक्कृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागताया लयम् नो मृत्युश्च तथा मृतं च समभून्ना नान्फोनः रात्रे स्थितिः
कालः कर्म गुणाश्च जीवनिवहा विश्वं च कार्यविभो चिल्लीरारतिमेयुषि त्वयि तथा निर्लीनता माययुः तेषान्नैव वदन्त्ययसत्त्वमयि को शक्त्यात्मना तिष्ठताम् नो चेत् किङ्गकनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च त्रिपरार्थकालविगता वीक्षां शिशुक्षात्मिकां विप्राणे त्वयि शुक्षुपे त्रिभुवनीपा माया स्वयं मायादः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान्विकास्य विदतुस्तस्यास्य हायक्रियाम् माया सन्निहितो प्रविष्ट वपुषा साक्षीति कीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः प्रतिबोधिता भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धितत्त्वमच्युतत् योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधान स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित् बोधनिष्पादकः तक्तेऽस्मिन् सविकल्पबोधकमहं तत्त्वं महाकल्वसौ सम्पुष्टं त्रिगुणैस्तमोतिपशुहुलं विष्णो भवत्प्रेरणात् शोकञ्च त्रिगुणक्रमात् त्रिविधतामासाद्य वैकारिकः भूयस्तैजस तामसा विधि भवन्नाट्येन सत्त्वामना देवानित्रियमानि नो कृत तिषा वातार्कपार्श्व्यस्विनः वह्नीन्द्राच्युतमित्रकान्त् विदुविधि श्रीरुद्र शारीरकान् भूमन्मानस बुद्ध्यहङ्कृतिमिल चित्ताख्य प्रत्यन्वितं तच्चान्धःकरण विभो तव फलात् तत्त्वांश एवासुजत् जातस्तैजसतो दशेन्द्रियगणस्तत्तामसांशात् पुनः तन्मान् तन्नभसो मृतत्पुरपते शब्दो च नित्यत्फलात् शुद्धात् व्योमततस्तज्जिद विभो स्पष्टन्ततो मारुतं तस्मात् रूपमतो महो दश रचं तोयं च गन्तं महीम् एवं माधव पूर्वकलनादात् धर्मान्वितम् भूतक्राममिमं त्वमेव भगवन् प्राकाश यस्तामसात् एते भूतकणा तदेन्द्रियगणा देवाश्च जाता पृथक् नोषे कुर्भुवनाण्डनिर्मितितौ देवैरग्निभिस्तथा गन्नानाविधसूक्तिभिर्नुत गुणस्तत्त्वान्यमूर्त्यान्विषन् चेष्टाशक्तिमुदीर्यतानि कटयन् ऐरण्यमण्डव्यताः अण्टन्दत्खलु पूर्वसृष्टसविले तिष्ठत्सहस्रं समाः निर्बिन्दन्न कृता चतुर्दश जगद्रूपविराटाह्वयम् साहस्रैकरबाध मूर्तनिवहैर्निःशेष जीवात्मकः निर्बाधोऽसि मरुत्परात् पुराधिपतस्मां त्रायस्व सर्वामयात् नारायणाखिलकुरो भगवन्नमस्ते नारायणाखिलकुरो भगवन्नमस्ते अथ षष्ठं दशकं विराटेहस्य जगदात्मत्ववर्णनम् एवं चतुर्दश जगत्मयताङ्कतस्य
पादालमेष तव पादतलौ तलौ वदन्ति पादोत्पते शमपि देव रसाल तलन्ते कुल्पत्वयं खलु महातलत्पुतात्मन् जङ्के तलातलमतो सुतलं चानु किञ्चोरू रूपा कयूकव वितलातले त्वे शोणीतलं जगनमम्प रमङ्गनाभिः वक्षश्चक्रनिलयस्तव चक्रपाणे ग्रीवामगस्तव मुखञ्च जनस्तवस्तु बालं शिरस्तव समस्तमयस्य सत्यम् एवं च कन्मयतनो जगदाश्रितैरप्यन्यैर्निबद्धपुषे भगवन्नमस्ते तत्ब्रह्मरन्त्रमपदमेश्वर विश्वगन्त चन्तांसि केशव गणास्तव केशभाषाः उल्लासि चिल्लियुग लसतृहिणस्य केहं पक्ष्माणि रात्रिति असौ सविता च नेत्रे निःशेष विश्वरचना चकडाक्षमोक्षक कर्णौ त्रिशोर्वियुगलन् तव नासिके त्वे लोभत्रपे च भगवन्नत श्रोतरोष्टौ तारागणश्च दशना शमनश्च तंश्च मायाविलाससहितं श्रसितं समीरक जिह्वाचलौ वचन मीश शकुन्तभक्तिः सिद्धादयस्वरगणा मुखरन्त्रमग्निर्देवाभुजास्तनयुग तव धर्मदेवः पृष्टं मन्त्वत धर्म इह देवमनः सुतांशुः अव्यक्तमेव कृतयाम्बुजमयं भुजाक्ष पुष्टिसमुद्रनिवका वचनम् असनं तु सन्त्ये शेव प्रजापतिरसौ वृषणौ समित्रः शोणीस्थलं मृगणापदयोर्नकाते अस्त्युष्टैः सन्तवमुखा गमनं तु कालः विभ्रादिवर्णभवनं वदनाब्ज बाहु चारूरूप्युक्मचरणं चरणं करुणाम्बुते ते संसारचक्रमयि चक्रधर्त्री ते वीर्यं मकासुरग नोस्तकुलानि शैलाः नाट्यसरित्समुद यस्तरवश्चरोम जीयाति वपुरनिर्वश नियमीश ईतृप्तकन्मयवपुस्तव कर्मवाचां कर्मावसानव समये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मनेते वातालयाति नमोऽस्तु निरन्तिरोगान् नारायणाखिल कुरो भगवन्नमस्ते नारायणाखिल कुरो भगवन्नमस्ते। अथ सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देव चतुर्दशात्मक जगद्रूपेण जातः पुनः तस्योत्त्वं खलु सत्यलोकनीलये ज्योतिषदाता स्वयं यं संसन्धि हिरण्यगर्भमखिल त्रैलोक्य जीवात्मकं यो भूत्पीठरजो विकार विकसन्नाना शिशुक्षारसः सोऽयं विश्वविसर्गदत्तहृदय सम्पन्यमानस्वयं बोधं कल्वन वाप्य विश्वविषयं चिन्ताकुलस्तस्तिवान् तावत्त्वं जगतां पतेतपदपेत्येवं हि वैहायसीं
वाणीमेनमशिष्टवस्तुतिक्षुकां कुर्वन्तप प्रेरणाम् कोऽसौ मामवद तत्त्वमानिति जलापूर्णे जगन्मण्डले इक्षुतीक्ष्य किमप्यनेक्षितवता आख्यातमुत्पश्यता दिव्यं वर्षसहस्रमात तपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयौ वैकुण्ठमेकात्मुतम् माया यत्र गतापि नो विकुरुते घाते जगत्यो बहिः शोकक्रोधविमोकसात्त्वसमुखा भावातु दूरं गताः तान्त्रानन्दझरी च यत्र परमज्योतिप्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूप विभो यस्मिन्नाम चतुर्भुजा करिमणि श्यामावतातत्विषः नानाभूषणरत्नती विदति च भक्तिप्राप्तदतावितो न तपता दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्वशमनौ वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादनकृत्यका विद्योतिता शान्तरा तत्पादाम्बुज सौरभैककुतुका लक्ष्मी स्वयल्लक्ष्यते यस्मिन् विस्मयनीय दिव्य विभवान् तत्ते पतन्ते किमे तत्रैवं प्रदिदर्शरसिते निजपते रत्नासतात्यासितं भास्वत्कोटिलसत्किरीटकटकात् या कल्पति प्राकृति श्रीवत्साङ्गितमातकौस्तुभ मणिच्छायारुणङ्कारणं विश्वेशान्धवरूपमैक्षत वितिस्तत्ते विभो पातु मे कालाम्बोधकलाय कोमल रुचि चक्रेण चक्रं दिशाम् आवृण्वानमुदारमन्तहसितस्यन्तःप्रसन्नाननम् राजत्कम्बुकतारि पङ्कजत श्रीमद्भुजामण्डलम् द्रष्टुस्तुष्टिकरौवपुस्तव विभो मत्रोगमुद्वासयेत् दृष्ट्वा सम्पृत सम्प्रम कमलभू त्वत्पादपातोरुहे हर्षावेशवशव्वतो निपतितः प्रीत्या कृताति भवन् जानास्येव मनीषितं मम विभो ज्ञानं तथा पातय कैतभवत्स्वरूपमर परमित् वाचस्तत्त्वान् तन्त्वान् वचे आताम्रे चरणे विनम्रमततं मततं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिर्बन्तो न पिञ्चायते विद्यापाश्यगिरं प्रदोष्य नितरां तच्चित्तकूटस्वयं सृष्टौ तं समुदैरस यशस्भगवन्नुल्लासयोल्लागताम् नारायणाखिल कुरो भगवन्नमत्ते नारायणाखिल कुरो भगवन्नमत्ते 1 minute